శ్రీమతి నమ రోజుకో శ్లోకంలో భాగంగా రామపట్టాభిషేకంలో ఇరవై ఆరవ శ్లోకం నుంచి నేర్చుకుందాం ఇది మంత్రిణ సర్వే సందిశ్యత పురోహితం నగరాన్నిర్యయుస్తూర్ణం రామదర్శన బుద్ధయ హరియుక్తం సహస్రాక్షో రథమింద్రయివా న रथमास्थाय रामो नगरमुत्तमम् जग्राह भरतो रस्मिन् शत्रुघ्नश्छत्रमाददे लक्ष्मणो व्यजनं तस्य मूर्ध्नि सम्पर्यवीजयत् श्वेतं च वालव्यजनं जग्राह पुरतः स्थितः अपरं चन्द्रसङ्कासं राक्षसेन्द्रो विभीषणः ऋषिसङ्घैस्तदाकाशे देव वैस्य समरुद्गणैः स्तूयमानस्य रामस्य शुश्रुवे मधुरध्वनिः ततः शत्रुञ्जयं नाम कुञ्जरं पर्वतोपमम् आरुरोह महातेजाः सुग्रीवः प्लवगर्शवः नवनागसहस्राणि ययुरास्थाय वानराः मानुषं विग्रहं कृत्वा सर्वाभरणभू ः शङ्खशब्द प्रणादैश्च दुन्दुभीनां च निःस्वनैः प्रययौ पुरुष व्याघ्रम् पुरीम् हर्म्यमालिनीम् ददृसुस्ते समायान्तम् राघवम् स विराजमानं विराजमानम् वपुषा रथे तदा ते वर्धयित्वा काकुत्स्थम् रामेण प्रतिनन्दिताः अनुजग्मुर्महात्मानम् भ्रातृभिः परिवारितम् अमात्यैर्ब्राह्मणैश्चैव तथा प्रकृतिभिर्वृतः श्रिया विरुरुचे रामो नक्षत्रैरिव चन्द्रमाः स पुरोगामिभिः स्तूर्यैः प्रव्याहरद्भिर्मुदितैः मङ्गलानि ययौरुतः अक्षतम् जातरूपम् च गानः कन्यास्तथा द्विजाः न रामोदकहस्ताश्च रामस्य पुरतो ययुः सख्यम् च रामः सुग्रीवे प्रभावं चानिलात्मजे वानराणां च चा तत्कर्म राक्षसानां च तद्बलम् विभीषणस्य संयोगम् आचचक्षे च मन्त्रिणां श्रुत्वा तु विस्मयं जग्मुः अयोध्यापुरवासिनः द्युतिमान्ये तदाख्याय रामो वानरसंवृतः हृष्टपुष्ट जनाकीर्णाम् अयोध्याम् प्रविवेशः ततो ह्यभ्युच्छ्रयन् पौराः पताकास्ते गृहे गृहे इक्ष्वाकाध्युषितम् रम्यम् आससादपितुर्गृहम् अथ ब्रवीद्राजसुतो भरतम् धर्मिणां वरम् अर्थोपहितया वाचा मधुरम् रघुनन्दनः पितुर्भवनमासाद्य प्रविश्य च महात्मनः कौसल्यां च सुमित्रां च कैकेयीम् अभिवाद्य च यच्च मद्भवनं श्रेष्ठम् सा शोकवनिकं महत् मुक्ता वैडूर्य सुग्रीवाय निवेदया तस्य तद्वचनं श्रुत्वा भरतः सत्यविक्रमः पाणो ीत्वा सुग्रीवं प्रविवेशतमालयम् ततस्तैलप्रदीपांश्च पर्यङ्कास्तरणानि च गृहीत्वा विविशुः क्षिप्रं शत्रुघ्नेन प्रचोदिताः उवाच च महातेजाः सुग्रीवं राघवानुजः अभिषेकाय रामस्य दूतान् आज्ञापय प्रभो सौवर्णा न्वानरेन्द्राणाम् चतुर्णाम् चतुरो घटान् ददौ क्षिप्रम् स सुग्रीवः सर्वरत्नविभूषितान् यथा प्रत्यूष समये चतुर्णाम् सागराम्भसाम् पूर्णैर्गठैः प्रतीक्षध्वम् तथा कुरुतवानराः एवं उक्ता महात्मानो वानरावारणोपमाः उत्पेतुर्गगनं शीघ्रं गरुडा इव शीघ्रगाः जाम्बवांश्च हनूमांश्च वेगदर्शी च वानराः वृषभश्चैव कलशान् जलपूर्णान् अथानयन् नदीशतानां पञ्चानां जलं कुम्भेषु च पूर्वात् समुद्रात् कलसम् जलपूर्णमथानयत् सुषेणः सत्त्वसम्पन्नः सर्वरत्नविभूषितम् वृषभो दक्षिणात् तूर्णम् समुद्राज्जलमाहरत् रक्तचन्दनशाखाभिः संवृतम् काञ्चनम् घटम् गवयः पश्चिमात्तोऽयम् अजहारमहर्णवात् रत्नकुम्भेन महता सीतम् मारुत उत्तराच्च जलम् शीघ्रम् गरुडानिलविक्रमः धर्मात्मा नलः सर्वगुणान्वितः ततस्तैर्वानरश्रेष्ठैः आनीतम् प्रेक्षतज्जलम् अभिषेकाय रामस्य शत्रुघ्नसचिवैः सह पुरोहिताय श्रेष्ठाय सुहृद्भश्च न्यवेदयत् ततः स प्रयतो रुद्धो वसिष्ठो ब्राह्मणैः सह रामं रत्नमये पीठे सह सीतं न्यवेशयत् वसिष्ठो वामदेवश्च जाबालिरथ काश्यपः कात्यायनः सुयज्ञश्च गौतमो विजयस्तथा विजयस्तथाभ्यषिञ्चन्न प्रसन्नेन सुगन्धिना सलिलेन सहस्राक्षम् वसवो वासवं यथा ऋत्विग्भिर्भ्रामणैः पूर्वम् कन्याभिर्मन्त्रिभिस्तथा योधैश्चैवाभ्य शिंचंस्ते सम्प्रहृष्टाः स सर्वोषधिरस्तैर्दिव्यैः देवतैर्नभसि स्थितैः चतुर्भिर्लोकपालैश्च सर्वैर्देवैश्च सङ्गतैः ब्रह्मणा निर्मितम् पूर्वम् किरीटम् रत्नशोभितम् अभिषिक्तः पुरा येन मनुस्तम् दीप्त तेजसम् तस्यान्ववाये राजानः क्रमाद्येनाभिषेचिताः सभायां हेमक्लुप्तायां शोभितायां महाजनैः रत्नैर्नानाविधैश्चैव चित्रितायां सुशोभनैः नानारत्नमये पीठे कल्पयित्वा यथाविधि विधि किरीटेन ततः पश्चात् वसिष्ठेन महात्मना ऋत्विग्भिर्भूषणैश्चैव समयोक्ष्यतराघवः छत्रं तु तस्य जग्राहशत्रुघ्नः पाण्डुरं शुभम् श्वेतं च वालव्यजनं सुग्रीवो वानरेश्वरः अपरं चन्द्रसंकासं वालव्यजनमुत्तमम् हृष्टो रामस्य जग्राह राक्षसेन्द्रो विभीषणः मालां ज्वलन्तीं वपुषा कांचनीं शतपुष्कराम् राघवाय ददौ वायुः वासवेन प्रचोदितः सर्वरत्नसमायुक्तं मणिरत्नविभूषितम् मुक्ताहारं नरेन्द्राय ददो शक्र प्रचोदितः प्रज गुर्देव गन्धर्वा ननृतुश्चाप्सरोगणाः अभिषेके तदर्हस्य तदा रामस्य धीमतः भूमिः सस्यवती चैव फलवन्तश्च पादपाः गन्धवन्ति च पुष्पाणि बभूवूराघवोत्सवे सहस्रशतमश्वानाम् धेनूनाम् च गवां तथा ददौ शतम् वृषान् पूर्वम् द्विजेभ्यो मनुजर्षवः त्रिशत् कोटिर्हिरन्यस्य ब्राह्मणेभ्यो ददौ पुनः नानाभरणवस्त्राणि महार्हाणि च राघवः अर्करश्मिप्रतीकासां काञ्चनी मनि विग्रहां सुग्रीवायस्रजं दिव्यां प्रायच्छन्मनुजर्षवः वैडूर्यमणिचित्रे च वज्ररत्नविभूषिते वालिपुत्राय धृतिमान् अङ्गदायाङ्गदे ददौ मणिप्रवरजुष्टं च मुक्ताहारम् अनु सीतायै प्रददौ समप्रभम् अरजे वाससी दिव्ये शुभान्याभरणानि च अवेक्षमाणा वैदेही प्रददौ वायुसूनवे अवमुच्यात्मनः कण्ठथारं जनकनन्दिनी अवैक्षत हरीन् सर्वान् भर्तारं च मुहुर्मुहुर् तामिङ्गितः सम्प्रेक्ष भाषे जनकात्मजाम् प्रदेहि सुभगे हारम् यस्य तुष्टासि भामिनी पौरुषम् विक्रमो बुद्धि यस्मिन्नेतानि सर्वसः ददौ सा वायुपुत्राय तम् हारम् असि तेक्षणा हनूमांस्तेन हारेण सुषुबे चन्द्रां सुचय गौरेण श्वेताभ्रेण यथा चलः ततो द्विविधमैन्दाभ्यां नीलाय च परन्तपः सर्वान् कामगुणान् वीक्ष्य प्रददौ वसुधाधिपः सर्ववानरवृद्धाश्च ये चान्ये वानरेश्वराः वासोभिर्भूषणैश्चैव यथार्हं प्रतिपूजिताः विभीषणोऽथ सुग्रीवो हनुमाञ्जाम्बवांस्तथा सर्ववानरमुख्याश्च रामेणाक्लिष्टकर्मणा यथार्हं पूजिताः सर्वैः कामैरत्नैश्च पुष्कलैः हृष्टमनसः सर्वे जग्मुरेव यथा गतम् नत्वा सर्वे महात्मानम् ततस्ते प्लवगर्षपाः विसृष्टापादिवेन्द्रेण किष्किम् धाम् अभ्युपागमन् सुग्रीवो वानरश्रेष्ठो दृष्ट्वा रामाभिषेचनम् पूजितश्चैव रामेण किष्किम् धाम् प्राविसत्पुरीम् रामेण सर्वकामैश्च यथार्हम् प्रतिपूजितः लब्ध्वा कुलधनम् राजा लङ्काम् प्रायाद्विभीषणः स राज्यमखिलम् शासन् निहतारिर्महायशाः राघवः परमोदारस्य स परयामुदा उवाच लक्ष्मणं रामो धर्मज्ञं धन्मवत्सलः आतिष्ठधर्मज्ञ मया सहेमां गां बलेना। तुल्यं मया त्वं पितृभिर्धृताया ताम् यौवराज्ये धुरमुद्वहस्वा सर्वात्मना पर्यनुनीयमानो यदा न सौमित्रिरूपैति योगम् नियुज्यमानोऽपि च यौवराज्ये ततोऽभ्यषिञ्चद्भरतम् पौण्डरीका स्वमेथाभ्यां वाजपेयेन च सकृत् अनैश्च विविधैर्यज्ञैः अयजत्पाधि वर्षवः राज्यं दशसहस्राणि प्राप्य वर्षाणि राघवः शताश्वमेथान् आजह्रे सदस्वान् भूरिदक्षिणान् आजानुलम्बबाहुः बाहुः समः स्कन्धः प्रतापवान् प्रता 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 लक्ष्मणानुचरो रामः पृथिवीम् अन्वपालयत् राघवश्चापि धर्मात्माम् प्राप्य राज्यम् अनुत्तमम् ईजे बहुविधैर्यज्ञैः स सुहृद् बान्धवः न पर्यदेवन्विधवा न च भयम् न व्याधिजम् भयं वापि रामे राज्यम् प्रशासतिम् निदस्युरभवल्लोको नानार्थः कञ्चिदस्पृशत् न च स्मरुद्धाम् बालानाम् प्रेतकार्याणि कुर्वते सर्वम् मुदितमेवासीत् सर्वो भवत् राममेवानुपश्यन्तो नाप्यहिंसन् परस्परम् आसन् वर्ष सहस्राणि तथा पुत्रसहस्रिणः निरामया विशोकाश्च रामे राज्यं प्रशासति रामो रामो राम इति प्रजानाम् अभवन् कथाः रामभूतम् जगदभूत् रामे राज्यम् प्रशासति नित्यपुष्पा नित्यफला नित्यफलातरवस्कम् धविस्तृताः काले वर्षे च पर्जन्यसुखस्पर्शश्च मारुतः ब्राह्मणा क्षत्रिया वैश्या शूद्रा लोभविवर्जिताः स्वकर्मसु प्रवर्तन्ते तुष्टा स्वैरेव कर्म आसन् प्रजाधर्मरता नानृताः सर्वे लक्षणसम्पन्नाः सर्वे धर्मपरायणाः दशवर्षसहस्राणि दशवर्षशतानि च भ्रातृभिः सहित श्रीमान् रामो राज्यम् अकारयत् धन्यम् यशस्यम् आयुष्यम् राज्ञाम् च विजयावहम् आदिकाव्यम् इदं त्वार्षम् पुरा वाल्मीकिना कृतम् यः पटे शृणुयाल्लोके नरः पापाद्विमुच्यते पुत्रकामस्तु पुत्रान् वै धनकामो धनानि च लभते मनुजो लोके श्रुत्वा रामाभिषेचनम् महीं विजयते राजा रिपुंश्चाप्यधितिष्ठति राघवेन यथा माता सुमित्रा लक्ष्मणेन च भरतेनेव कैकेयी जीवपुत्रास्तथा स्त्रियः भविष्यन्ति सदानन्दाः पुत्रपौत्रसमन्विताः श्रुत्वा रामायणमिदं दीर्घमायुश्च विन्दति रामस्य विजयं चैव सर्वम् अक्लिष्टकर्मणः शृणोति य इदम् काव्यम् अर्षं वाल्मीकिना कृतम् श्रद्धानो जितक्रोधो दुर्गान्यतितरत्यसौ समागमं प्रवासाम् ते लभते चापि बान्धवैः प्रार्थिताम् सवरान् सर्वान् प्राप्नुयादि राघवात् श्रवणेन सुराः सर्वे प्रीयन्ते सम्प्रसृण्वतां विनायकाः साम्यन्ति गृहे तिष्ठन्ति यस्य वै विजयेतमहीं राजा प्रवासी स्वस्ति मां रजेत् स्त्रियो रजस्वला श्रुत्वा पुत्रान् सूयुरनुत्तमान् पूजयंश्च पठंश्चेमम् इतिहासं पुरातनं सर्वपापात् प्रमुच्येत दीर्घमायुरवाप्नुयात् प्रणम्यसिरसान्नित्यं श्रोतव्यं क्षत्रिय द्विजात् ऐश्वर्यं पुत्रलाभश्च भविष्यति न संशयः रामायणमिदं कृत्स्नं शृण्वतः पठतः सदा प्रीयते सततं रामः स हि विष्णुः सनातनः आदिदेवो महाबाहुः हरिर्नारायणः प्रभुः साक्षात् रामो रघुश्रेष्ठः शेषो लक्ष्मण उच्यते कुटुम्बरुत् िं धनधान्यवृद्धिम् श्रियश्च मुख्या सुखमुत्तमम् च श्रुत्वा शुभं काव्यमिदम् महार्थम् प्राप्नोति सर्वाम्भुविचार्थ सिद्धिम् आयुष्यमारोग्यकरम् यशस्य सौभ्रातृकम् बुद्धिकरम् सुखम् च श्रोतव्यमेतन्नियमेन सद्भिः आख्यानमोजस्कर मृद्धिकामैः एवमेतत्पुरा वृत्तमाख्यानम् प्रव्याहरत तविस्रप्थम् बलम् विष्णो प्रवर्धताम् देवाः सर्वे तुष्यन्ति ग्रहणात् श्रवणात् तथा रामायणस्य श्रवणात् तुष्यन्ति पितरस्तथा भक्त्या रामस्य ये चेमां संहितां मृषिणा कृताम् लेखयन्तिह च नराः तेषां वासस्त्रिविष्टपे इत्यार्शे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां युद्धकाण्डे श्रीरामपट्टाभिषेकोषः एकत्रिशं तदुत्तरशततमः सर्गः यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देवनारायण नमोऽस्तु